जमुना नाम्न्याः वीरेन्द्र नामधेयस्य राजश्री नाम्न्याः अस्मनोटि गोत्रोद्भवस्य शीलं कृष्ण नामधेयस्य राधा नाम्न्याः रमेश नामधेयस्य श्वेता नाम्न्याः देवांश नामधेयस्य जलनील गोत्रोद्भवस्य कंदुकूरी बुच्चय्य नामधेयस्य राजव्वा नाम्न्याः तिरुपति नामधेयस्य रम्या नाम्न्याः श्रीवत्सव नामधेयस्य तपस्वी नाम्न्याः रेणुल्ल गोत्रोद्भवस्य वेल्म सत्यनारायण रेड्डी नामधेयस्य माधवी नाम्न्याः तन्मयी नामधेयस्य चेतन नामधेयस्य दैव महर्षि गोत्रोद्भवस्य जल्ल नरसय्य नामधेयस्य लक्ष्मी नाम्न्याः संतोष नामधेयस्य शिरीषा नाम्न्याः निपेक्षा नामधेयस्य जावली गोत्रोद्भवस्य समुद्राल नरसय्य नामधेयस्य सुवर्णा नाम्न्याः तिरुपति नामधेयस्य लता नाम्न्याः विष्णु नामधेयस्य श्रीनिवास नामधेयस्य मानसा नाम्न्याः चंद्रहासिनी नामधेयस्य अक्षया नाम्न्याः शामनाथ नामधेयस्य चमन महर्षि गोत्रोद्भवस्य वड्डपल्ली भूमय्य नामधेयस्य वसंता नामधेयस्य पीतांबर नामधेयस्य पुरुष गोत्रोद्भवस्य कल्लड किशोर नामधेयस्य गीता नाम्न्याः वैष्णवी नामधेयस्य रंजित नामधेयस्य सौम्या नाम्न्याः महन्या नामधेयस्य महन्वेश नामधेयस्य तस्मनूर गोत्रोद्भवस्य सुंकरी रवि नामधेयस्य ममता नाम्न्याः दिग्नज नामधेयस्य शुद्धिक नामधेयस्य भारद्वाज गोत्रोद्भवस्य कुर्माचलम शरद्बाबू नामधेयस्य श्रीदेवी नाम्न्याः आश्रिता नाम्न्याः मातृश्री कमला नाम्न्याः पशुल्ल गोत्रोद्भवस्य कंदुकूरी रवीन्द्र नामधेयस्य पद्मावती नाम्न्याः किरण नामधेयस्य गौतमी नाम्न्याः प्रगुंसाई नामधेयस्य अव्यंसाई नामधेयस्य किशोर नामधेयस्य श्वेता नाम्न्याः विश्वक्साई नामधेयस्य विहांसाई नामधेयस्य कण्वऋषि गोत्रोद्भवस्य चिट्याल राजाराम नामधेयस्य सुगुणा नाम्न्याः रवि नामधेयस्य लता नाम्न्याः विश्वंत नामधेयस्य ऋत्विक नामधेयस्य तक्षु ब्रह्मर्षि गोत्रोद्भवस्य श्री कोटि कलिंगराजु नामधेयस्य नवीना नाम्न्याः ऋषिकेश नामधेयस्य अगस्त्या नाम्न्याः तक्षु ब्रह्मर्षि गोत्रोद्भवस्य श्री कोटि कालीशंकर नामधेयस्य जलजा नाम्न्याः अर्जुन नामधेयस्य पिंबाल गोत्रोद्भवस्य चिटी सुधाकर राव नामधेयस्य अंजलि नाम्न्याः रामकृष्णराव नामधेयस्य मधुरिता नाम्न्याः राजा त्रिलोचन राव नामधेयस्य राजा त्रिनाथ राव नामधेयस्य मार्कंडे गोत्रोद्भवस्य गब्बल गंगन्ना नामधेयस्य सुजाता नाम्न्याः साईचरण नामधेयस्य जनील गोत्रोद्भवस्य यनगंदुल गंगराजम नामधेयस्य गीतांजलि नाम्न्याः आद्या नामधेयस्य नित्यनेनी नाम्न्याः पिंबाल गोत्रोद्भवस्य चीटी लक्ष्मण राव नामधेयस्य शैलजा नाम्न्याः विनीतराव नामधेयस्य प्रमोदा नाम्न्याः विकासराव नामधेयस्य हर्षिणी नाम्न्याः तस्मनूर गोत्रोद्भवस्य इनमुल भूमय्य नामधेयस्य वज्रव्वा नाम्न्याः प्रदीप नामधेयस्य मौनिका नामधेयस्य हरिरुद्रनंदन नामधेयस्य संस्कृति नाम्न्याः गंगपुत्र गोत्रोद्भवस्य गुम्मुल भूमय्य नामधेयस्य पद्मा नाम्न्याः सतीश नामधेयस्य श्यामला नाम्न्याः श्राव्या नामधेयस्य सतीष्का नामधेयस्य जोगेपल्ली आनंदराव नामधेयस्य स्वरूपा नाम्न्याः संजीवराव नामधेयस्य गुम्मल सतीश नामधेयस्य कीर्तना नाम्न्याः वर्णिका नाम्न्याः दिविज्ञा नाम्न्याः पडिपाल गोत्रोद्भवस्य खंड संजीव नामधेयस्य राधा नाम्न्याः भरद्वाज नामधेयस्य कमंडल गोत्रोद्भवस्य कासारप कार्तिक नामधेयस्य दीपिका नाम्न्याः जनिलील गोत्रोद्भवस्य नल्लूरु चंद्रव्वा नामधेयस्य प्रशांत नामधेयस्य रोशिनी नाम्न्याः आयांश नामधेयस्य जंकुटी लक्ष्मीबाई नामधेयस्य जंगिली पोषव्वा नामधेयस्य पुरुष गोत्रोद्भवस्य कल्लड दशरथ नामधेयस्य राधिका नाम्न्याः जशवंत नामधेयस्य श्रीवल्ली नाम्न्याः शेर राजमौली